वासुदेवाय नमः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। विष्णोर्नुकं वीर्याणि प्रवोचं यः पार्थिवानि विममे रजागुंसियो अस्कबायदुत्तरगुं सतस्तं विचक्रमाणस्त्रेदोरुगायो विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णो श्नक्त्रेस्तो विष्णो स्यूरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा तस्य प्रियमभिपातो अस्यां नरो यत्र देवयवो मदन्ति पुरुक्रमस्य स हि बन्धुरित्ता विष्णो परे परमे मध्व उत्सः प्रतद्विष्णुस्तव देव्तीर्याय मृगो न भीमकुचरो गिरिष्ठाः यस्योरुषु त्रिषु विक्रमणेषु अधिक्षियन्ति भुवनानि विश्वा करो मात्रया तनुवावृतान न ते महित्वमन्वश्नुवन्ति उवेते विद्मरजसि पृथिव्या विष्णो देवत्वं परमस्य वित्से विचक्रमे पृथिवीमेषयेतां क्षेत्राय विष्णुर्मनुषे दशस्यन् ध्रुवासो वस्य कीरयोजनसः उरुक्षितगुं सुजनिमाचकार तृदेव पृथिवीमेष एतां विचक्रमे शतर्च सम्महित्वा प्रविष्णुरस्तु तव सस्तवीया वेषगृह्यस्य स्थविरस्य नाम अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तदामवे इदं विष्णुर्विचक्रमे त्रेधानि दधे पदं समूढमस्य पाकुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णु कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्य सखा तद्विष्णो परमं पदगुं सदा पश्यन्ति सूरयः दिवीव चक्षुरा ततं तद्विप्रासो विपन्यवो जागृवागुं सस्वमिन्दते विष्णोर्यत्परमं पदं पर्याप्य अनन्तरायाय सर्वस्तोमोति रात्रौ उत्तममहर्भवति सर्वस्याप्यै सर्वस्य चित्यै सर्वमेव तेनाप्नोति सर्वं